नमो नमः प्रियमित्राणि स्वागतमस्ति भवतां भवतीनां च। साम्प्रतं वयं सर्वे व्यवहारप्रदीपस्य अध्ययनं कुर्मः। व्यवहारप्रदीपे अद्य वयं द्वितीयस्तबकं द्वितीयं पाठं पठामः। पुस्तकं दृश्यते किं? भवन्तः पुस्तकं पश्यन्ति? न पश्यन्ति न चेत् दृश्यते वा? इदानीं न दृश्यते दृश्यते, पुस्तकं? न दृश्यामि। न दृश्यते। इदानीं दृश्यते? दृश्यते। शोभनं, बहु सम्यक्। द्वितीयः पाठः, द्वितीयस्तबकः, तृतीया विभक्तिः। वयं व्यवहारप्रदीपे इत्यस्मिन् पुस्तके सप्तमी विभक्तिपर्यन्तं पठामः। सर्वाः विभक्तिः पठनीया, सम्यक् अध्येतव्या। अजन्तशब्दानां तृतीया प्रयोगा। अजन्तशब्दाः अच् अन्तः अजन्तः। यस्य शब्दस्य अन्तिमे स्वरवर्णाः भवन्ति ते शब्दाः अजन्ताः। तेषाम् अजन्तशब्दानां वयं तृतीया प्रयोगाः अर्थात् तृतीया विभक्तौ कुर्मः। यथा पाणि शब्द अस्ति, तो पाणि शब्द का कथम अस्ति? इकार अस्ति, ह्रस्वइकारात् अजन्त अस्ति। तो पाणि इत्यस्य तृतीया एकवचने भवति पाणिना। पाणि इत्यस्य तृतीया विभक्तो पाणिना। बालकः पाणिना खादति। बालकः कथं खादति अथवा केन खादति? उत्तरं वदतु। बालकः पाणिना खादति। शोभनं। द्वितीयं वाक्यं द्विवचने, पाणिना एकवचने, तृतीया एकवचने, अब द्विवचने पाणिभ्यां, बहुवचने पाणिभिः। शिष्यः काभ्यां नमस्करोति। शिष्यः पाणिभ्यां नमस्करोति। चतुर्भुजः कैः शोभते। चतुर्भुजः पाणिभिः शोभते। पाणिना पाणिभ्यां पाणिभिः। अत्र पाणि इति शब्दस्य पाणिः एकवचने भवति पाणिः, प्रथमा एकवचने, किन्तु तृतीया एकवचने पाणिना। तृतीयायां द्विवचने पाणिभ्यां, बहुवचने पाणिभिः। पाणिना खादति, पाणिभ्यां नमस्करोति, पाणिभिः शोभते। प्रश्नः अस्ति, बालकः केन खादति? बालकः पाणिना खादति। शिष्यः काभ्यां नमस्करोति? शिष्य पाणिभ्यां नमस्करोति। चतुर्भुजः कैः शोभते? चतुर्भुजः पाणिभिः शोभते। अग्रिमं वाक्यं वदतु। अर्चकः साधुना सह अर्चति। सुरेशः साधुभ्यां सह गच्छति। महाराजः साधुभिः सह विचार्यति। अत्र साधु शब्दः उकारान्तः। साधुना तृतीया एकवचने सहयोगे तृतीया विभक्तेः प्रयोगः भवति। तो अर्चकः केन सह अर्चति? अर्चकः साधुना सह अर्चति। सुरेशः काभ्यां सह गच्छति? सुरेशः साधुभ्यां सह गच्छति। महाराजः कैः सह विचारयति? महाराजः साधुभिः सह विचार्यति। अग्रे ऋकारान्त शब्द यथा भ्रातृ, तृतीया एकवचने भ्रात्रा, द्विवचने भ्रातृभ्यां, बहुवचने भ्रातृभिः। कृष्णः केन सह गच्छति? कृष्णः भ्राता बलरामेण सह गच्छति। रामः काभ्यां सह भाषते? रामः लक्ष्मण भ्राताभ्यां भ्रातृभ्यां सह भाषते। रामः
लक्ष्मण भरताभ्यां भ्रातृभ्यां सह भाषते। युधिष्ठिरः कैः सह गुरुं प्रणमति। युधिष्ठिरः भ्रातृभिः सह गुरुं प्रणमति। शोभनम्। अर्थापि स्पष्टः अस्ति अत्र युधिष्ठिरः भाइयों के साथ गुरु को प्रणाम करता है। युधिष्ठिर तो भाइयों के साथ तो बहुत सारे भाई हैं, तो अत्र अतः एव अत्र बहुवचनम तृतीया बहुवचनम सहयोगे तृतीया विभक्ति, तो बहवः भ्रातरः सन्ति अतः भ्रातृभिः सह गुरु प्रणमति। द्विवचने तृतीया द्विवचने भ्रातृभ्यां लक्ष्मण भरताभ्याम, एक वचने भ्रात्रा भ्रात्रा भ्रातृभ्यां भ्रातृभिः। ऋकारांत शब्दः भवत् अजन्त शब्दः अस्ति, ऋकारांत शब्दः भ्रातृशब्दः कीदृशः अजन्तः। इदानीम् अग्रे स्त्रीलिङ्गे वयं प्रयोगं कुर्मः। यथा सेवकः द्रोण्या जलं पूरयति। सेवकः कया जलं पूरयति? सेवकः द्रोण्या जलं पूरयति। महिला द्रोणीभ्यां जलम् आनयति। महिला काभ्यां जलम् आनयति? महिला द्रोणीभ्यां जलम् आनयति। बाला द्रोणीभिः लताः सिञ्चन्ति। बालाः काभिः लताः सिञ्चन्ति? बालाः द्रोणीभिः लताः सिञ्चन्ति। उत्तम। अत्रापि द्रोणी शब्दः दीर्घ इकारान्तः अजन्त शब्दः, तो हि द्रोणी में ईकार अस्ति, द्रोणी मध्ये अन्तिमे ईकारः। पश्यतु द्रोणी दीर्घ इकारान्तः अजन्त शब्दः, किन्तु तृतीया विभक्तो वयम् अभ्यासं कुर्मः। एकवचने तृतीया एकवचने भवति, तृतीयायां द्रोण्या, द्विवचने द्रोणीभ्यां, बहुवचने द्रोणीभिः। साधन योगे तृतीया विभक्ति भवति साधनार्थया। तो कया तद्रोण्या, काभ्यां द्रोणीभ्यां और काभिः द्रोणीभिः। अग्रे कूपी कूप्या कूपीभ्यां कूपीभिः। शिशिरः कूप्या दुग्धं पिबति। शिशिरः कूप्या किं पिबति? शिशिरः कूप्या दुग्धं पिबति। बालकः कूपीभ्यां जलं पिबति। बालकः कूपीभ्यां किं पिबति? बालकः कूपीभ्यां जलं पिबति। भक्ताः कूपीभिः गङ्गाजलम् आनयन्ति। भक्ताः कूपीभिः किम् आनयन्ति? भक्ताः कूपीभिः गङ्गाजलम् आनयन्ति। तर्हि एकवारम् उच्चारणं कुर्वन्तु। कूप्या कूपीभ्यां कूपीभिः। कूप्या कूपीभ्यां कूपीभिः। अत्रापि दीर्घ इकारान्तः अस्ति। कूपी शब्दः दीर्घ इकारान्तः स्त्रीलिङ्ग शब्दः अजन्त शब्दः। अग्रे यशोदा रज्ज्वा कृष्णं बध्नाति। यशोदा रज्ज्वा कब बध्नाति? यशोदा रज्ज्वा कृष्णं बध्नाति। रज्जुभ्यां जवनिकाम् अपसारयति। संचालकः रज्जुभ्यां काम् अपसारयति? संचालकः रज्जुभ्यां जवनिकाम् अपसारयति। कृषकः रज्जुभिः काष्ठानि बध्नाति। कृषकः रज्जुभिः कानि बध्नाति? कृषकः रज्जुभिः काष्ठानि बध्नाति। अत्रापि अस्ति उकारान्तः रज्जु शब्दः। रज्जु अस्यैव तृतीया विभक्तो एकवचने रज्ज्वा रज्जुभ्यां रज्जुभिः इति प्रयोगः भवति। अग्रिमम् अस्ति वाक्यं पुत्रः मात्रा सह खादति। पुत्रः कया सह खादति? पुत्र मात्रा सह खादति। राजकुमारः मातृभ्यां सह शालां गच्छति। राजकुमारः काभ्यां सह शालां गच्छति?
राजकुमारः मातृभ्यां सह शालां गच्छति। गच्छति। भरतः मातृभिः सह देवं पूजयति। भरतः काभिः सह अथवा भरतः मातृभिः सह कं पूजयति? भर्तः भरतः मातृभिः मातृभिः सह सह देवं देवं पूजयति। पूज्यति। अत्र एक माता अस्ति तर्हि मात्रा सह, माताद्वयं तर्हि मातृभ्यां सह, यदि बहव्यः तर्हि मातृभिः सह, मातृभिः। मात्रा मातृभ्यां मातृभिः। मातृभिः अग्रे मात्रा मातृभ्यां मातृभिः। सो इदानीं नपुंसकलिङ्गे अभ्यासं कुर्मः। हा? कानः अक्षणा पश्यति। कानः कथं पश्यति? कानः अक्षणा पश्यति। अथवा केन पश्यति? केन तो अक्षणा। जनः अक्षिभ्यां पर्वतं पश्यति। जनः काभ्यां पर्वतं पश्यति? जनः अक्षिभ्यां पर्वतं पश्यति। शिवः अक्षिभिः शोभते। शिवः कैः शोभते? शिवः अक्षिभिः शोभते। अक्षणा अक्षिभ्याम् अक्षिभिः। प्रथमा एकवचने किं भवति रूपम्? अक्षिभ्याम् अक्षिभिः। प्रथमा एकवचने अक्षिभिः। अक्षि अक्षिणे अक्षिणी अक्षि अक्षिणे अक्षिणी अक्षणा तृतीया अक्षि नपुंसकलिंग ना? आम् नपुंसक। अक्षि अक्षिणे अक्षिणी अक्षणा अक्षिभ्याम् अक्षिभ्यः। इदानीं मल्लः जानुना प्रहरति। मल्लः कथं प्रहरति? मल्लः जानुना प्रहरति। जानुना कथम भी कर सकता हूँ अथवा केन किससे प्रहार करता है? घुटना से। मल्लह जो है मल्लः जानुना प्रहरति। शिशुः जानुभ्यां चलति। शिशुः जानुभ्यां चलति। शिशवः कैः चलन्ति? शिशवः जानुभ्यां चलन्ति। तो जानुना जानुभ्यां अग्रे अजन्त शब्दानां तृतीया प्रयोगाः। वाक्यानि वदन्तु भवत्यः। शिशु पाणिना खादति। शिशु पाणिना खादति। अग्रे छात्र पाणिभ्यां खनति। खनति अर्थात खननम करोति। दोनों हाथ से गड्ढा खोदता है छात्र। आगे जनाः पाणिभिः कार्यं कुर्वन्ति। अग्रे साधुना सह राजा उपविशति। साधुभ्यां सह पंडितः विचार्यते। साधुभिः सह जना आलापं कुर्वन्ति। जगन्नाथः भ्राता सह रथयात्रां करोति। माइक म्यूट करिए तो जी सुधा जी, सब लोग माइक म्यूट करिए। राजीव जी माइक म्यूट करके रखिए। ध्वनि भवती। पार्वती जी भवती वदतु। दात्रा कहाँ से बोलना है? वदतु। जगन्नाथः भ्रात्रा सह रथयात्रां करोति। सुभद्रा भातृभ्यां सह विराजते। रामः भातृभिः समं तिष्ठति। दात्रा विना महत् कार्यं न भवति। दातृभ्यां विना एतत् कार्यम् अपूर्णम्। दातृभिः विना दरिद्राः कष्टम् अनुभवन्ति। जनाः गवा बहुकार्यं साधयन्ति। कृषकः गोभ्यां क्षेत्रं कर्षति। गोभिः गृहं पवित्रं भवति। अत्र भूपतिना अस्ति तृतीया एकवचने। जब समासः भवति तदा भूपतिना। केवलं पति शब्द अस्ति तर्हि पति शब्दस्य तृतीया विभक्तो पत्या भवति। किन्तु यदा भू भवति तदा भूपतिना भूपतिभ्यां भूपतिभिः इति ध्यातव्यं। किन्तु पति शब्दस्य तृतीया एकवचने पत्या भवति। पत्या पतिभ्यां पतिभिः। पति शब्दस्य रूपं तृतीया एकवचने पत्या इति भवति। पति शब्दान्तस्य यदा समासे पति शब्दः अन्ते भवति। पश्यतु अन्ते अस्ति न पति।
भू अग्रे पति अन्ते तदा भूपतिना इति वत् रूपं भवति। सम्यक्। तृतीया अति स्त्रीलिंगे इदानीं वाक्यानि वदतु। मालया कः शोभते? मालया कण्ठः शोभते। मालाभ्यां नारी भूषिता। मालाभिः देवः शोभते। सम्यक्। पङ्क्त्या छात्राः गच्छन्ति। सम्यक्। पङ्क्तिभ्यां सारसाः यान्ति। पङ्क्तिभिः छात्राः तिष्ठन्ति। पुत्र्या माता सन्तुष्यति। पुत्रीभ्यां पिता हृष्यति। पुत्रीभिः किं न साध्यते। धेन्वा कृष्णः शोभते। धेनुभ्यां गृहं शोभते। धेनुभिः गोशाला शोभते। वध्वा गृहं सुशोभते। वधूभ्यां श्वश्रुः नन्दति। वधूभिः गृहस्थाः नन्दन्ति। मात्रा सह शिशुः क्रीडति। मातृभ्यां बालकृष्णः मोदते। मातृभिः सह शिशवः क्रीडन्ति। प्रमुखरूपेण वयम् अद्य तृतीया विभक्तेः प्रयोगं पुल्लिङ्गे स्त्रीलिङ्गे नपुंसकलिङ्गे च कुर्वन्तः स्मः कुर्मः। यथा माला अस्ति किन्तु तृतीया एकवचने तृतीयैकवचने मालया, द्विवचने मालाभ्यां, मालया मालाभ्यां मालाभिः, पङ्क्त्या पङ्क्तिभ्यां पङ्क्तिभिः, पुत्र्या पुत्रिभ्यां पुत्रिभिः, धेन्वा धेनुभ्यां धेनुभिः, वध्वा वधूभ्यां वधूभिः, मात्रा मातृभ्यां मातृभिः। किन्तु कथं वाक्यं निर्मीयते, कथं वाक्यानां निर्माणं भवति? क्रियायोगेन। का क्रिया आवश्यकी भवति? यथा मालया, तर्हि मालया कण्ठः शोभते। अत्र क्रिया अस्ति शोभते। कः शोभते? कण्ठः शोभते। कण्ठः कथं शोभते? कण्ठः मालया शोभते। एवं द्विवचने प्रयोगः करणीयः प्रयोगः यदि मालाभ्यां तर्हि नारी भूषिता। भूषिता नारी काभ्यां? मालाभ्यां। साधनम् अस्ति मालाद्वयमस्ति तर्हि मालाभ्याम्। अधिकमस्ति मालाभिः देवः शोभते। शोभते अत्र क्रिया अस्ति किन्तु शोभते कः? देवः। कथं शोभते? कैः शोभते? बहुवचन शब्दस्य यदि प्रयोगः कर्तव्यः, माला शब्दस्य आकारात् शब्दस्य वाक्यं निर्मातव्यं तर्हि मालाभिः देवः शोभते। एवं प्रकारेण बहूनि वाक्यानि अस्माभिः रचनीयानि, भिन्न भिन्न उदाहरणानि। मालाभिः देवः शोभते, मालाभिः गुरुः शोभते। एवं प्रकारेण तथैव। महोदय दूसरी लाइन में ने ये पंक्तिभ्यां सरसाः यान्ति। बच्चे जो है वो पंक्ति पूर्वक जा रहे हैं तो पंक्ति बद्ध जा रहे हैं तो पंक्त्या छात्राः गच्छन्ति। अब दो पंक्ति ऊपर आकाश में जो है उड़ते हैं ना, सारसाः यान्ति जाते हैं, तो दो पंक्ति में कभी कभी आप देखते होंगे ऊपर में सारस के लिए आया है गुरुजी। हाँ, यान्ति मतलब जाता है। या प्रापणे धातु आ लगा देंगे उपसर्ग तो आयाति हो जाएगा, और या याति यातः यान्ति। ठीक है, जाते हैं पंक्तिबद्ध दो पंक्ति से। और पंक्ति भी बहुत पंक्तियों छात्राः तिष्ठन्ति। समझ में आ गया गुरुजी? पानी हाथ को कहते हैं। किसको? हाथ मैंने पानी। हाँ, पानी ना एक कॉमन सेंस से मैंने अर्थ निकाला, लेकिन पानी तो पानी ग्रहण कहलाता है, वो हस्तदान कहलाता है। इसीलिए तो पानी ग्रहण हाथ को पकड़ पानी ग्रहण इसी से कहते हैं ना। इसीलिए पानी ग्रहण होता है। पानी शब्दस्य हस्त। पानी शब्दस्य हस्त। वाह कृष्ण मोहना शोभन। उसी तरह हम लोग यहाँ सबका प्रयोग देख रहे हैं कि कैसे स्त्रीलिंग में तृतीया विभक्ति का प्रयोग हो करके वाक्य बन रहा है। तो यहाँ सारे स्त्रीलिंग शब्द हैं। माला शब्द कैसा है?
कथम् अस्ति आकारांत शब्दः स्त्रीलिंग शब्दः अस्ति अजंत स्त्रीलिंग शब्दः अस्ति अच अंत अच अर्थात स्वर है आ है ना स्वर माला पंक्ति पुत्री धेनु वधू मात्रा एते शब्दाः अजंत शब्दाः स्त्रीलिंग शब्दाः समझ में आगच्छति हाँ सर्वं जी अवगम्यते शोभनम् उत्तमम् अग्रे चलामः नपुंसकम् एकवारं पश्यामः अक्षणाकाणः गीतं गायति अक्षिभ्यां जनाः पश्यन्ति अक्षिभिः सहस्राक्षः इन्द्रः शोभते जानुना मल्लः प्रहरति जानुभ्यां क्रीडापटुः क्रीडति जानुभिः वीराः शोभन्ते अक्षणाकाणः गीतं गायति कः गायति काणः गायति काणः कथं गीतं गायति भो अक्षणा ठीक है एक आंख से काना जो व्यक्ति है वह गीत अक्षणा काणः गीतं गायति अक्षिभ्यां जनाः पश्यन्ति अक्षिभी लोग तो आंखों से दो आंख से देखते हैं ना तो अक्षिभ्याम जनाः पश्यन्ति और बहुत सारे आंखों से जो सहस्राक्ष है सहस्राणि अक्षीणि येषाम सहस्राक्षः तो सहस्राक्षः इंद्रः शोभते कई अक्षिभिः नपुंसक में भी प्रयोग हो गया नपुंसक शब्दस्य अपि प्रयोगम् अत्र वयं पश्यामः जानुना मल्लः प्रहरति प्रहरति कः मल्लः कथं प्रहरति जानुना तर्हि जानुनि इति नकारान्त इति नपुंसक शब्द गुरुजी जरा ये बता दो अक्षी भी सहस्राक्षः इंद्रः शोभते बहुत सारे आंखों से युक्त जो सहस्राक्ष है वह इंद्र सुशोभित होते हैं ठीक है सहस्राक्ष मतलब जिनके आंख हजारों हैं सहस्र में आंख सहस्र मतलब हजार अक्ष हजार आंखों के साथ जो है ऐसे इंद्र जो है सुशोभित होते हैं ठीक है शोभन्ते यहाँ बहुवचने सुशोभिताः भवन्ति शोभन्ते अर्थात सुशोभिताः भवन्ति तर्हि एकवारं पुल्लिंगम स्त्रीलिंगम नपुंसकलिंगम उच्चारणं कुर्वन्तु झटिति पाणि शब्दस्ति इकारान्तः पाणि शब्दः इकारान्तः पुल्लिंगः चरतु उच्चारणं करोतु तृतीया एकवचने वदतु वदामि इकारान् पाणि पाणिना पाणिभ्यां पाणिभिः उकारान्तः साधु साधुना साधुभ्यां साधुभिः ऋकारान्तः भ्रातृ भ्रात्रा भ्रातृभ्यां भ्रातृभिः अकारान्तः गो गवा गोभ्यां गोभिः अत्र इकारान्त उकारान्त ऋकारान्त ओकारान्त एते शब्दाः अजन्त शब्दाः पुल्लिंग शब्दः अजन्त शब्दाः पुल्लिंग अजन्ताः अच अन्ताः अजन्ताः अग्रे स्त्रीलिंग वदतु स्त्रीलिंगे इकारान्त पंक्तिः पंक्त्या पंक्तिभ्यां पंक्तिभिः इकारान्त नदी नदी नद्या नदीभ्यां नदीभिः उकारान्तः चंचु चंचुवा चंचुभ्यां चंचुभिः उकारान्त वधू वध्वा वधुभ्यां वधुभिः ऋकारान्तः मातृ मात्रा मातृभ्यां मातृभिः एतत् शब्दः स्त्रीलिंग शब्दः नपुंसकलिंगे इकारान्त अक्षि अक्षिणा अक्षिभ्याम अक्षिभिः उकारान्तः नपुंसकलिंगे जानुना जानुना जानुभ्यां जानुभिः शोभनं बहु सम्यक् उत्तमम् अग्रे वयं पुनः श्वः नूनमेव पठिष्यामः पूर्वं वयं रचनानुवाद कौमुदीं पठिष्यामः अनन्तरं वयं पुनः स्वपुस्तकं पठामः अध्ययनं कुर्मः संस्कृतेन वयम् अध्ययनं कुर्मः संस्कृतेन वदामः संस्कृतेन पठामः शुभं भूयात् सर्वेभ्यो नमो नमः शान्तिमन्त्रेण समापयामः वदतु शान्तिमन्त्रं कः वदति
सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। नमो नमः। शुभरात्रि। शुभरात्रि नमः। पुनर्मिलामः। नमो नमः। शुभकामना।